शैलपुत्री देव्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूलाधार स्थितां प्रथम दुर्गां त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता। प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनः भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूलाधार स्थितां प्रथम दुर्गां त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता। प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनः भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरीमूलाधार स्थितां प्रथम दुर्गां त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता। प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनः भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां
वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधार स्थितां प्रथम दुर्गां त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं प्रथमं दुर्गा त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनः भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधार स्थितां प्रथम दुर्गां त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं प्रथमं दुर्गा त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनः भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधार स्थितां प्रथम दुर्गां त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं प्रथमं दुर्गा त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनः भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु
मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधार स्थितां प्रथम दुर्गां त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं प्रथमं दुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनः भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधार स्थितां प्रथम दुर्गां त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं प्रथमं दुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनः भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधार स्थितां प्रथम दुर्गां त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं प्रथमं दुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनः भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै नमस्तस्यै
नमस्तस्यै नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधार स्थितां प्रथम दुर्गां त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं प्रथमं दुर्गा त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनः भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधार स्थितां प्रथम दुर्गां त्रिनेत्रां पट्टाम्बरपरिधानां रत्ना किरीटानामालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बनीं प्रथमं दुर्गा त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान् सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनः भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्।